अथ पृथ्वी गीता अथ अष्टादशोऽध्यायः पृथ्वी मोक्ष संन्यास संयोगः। मानव उवाच हे जगन्मातरं देवी मोक्षस्य परमं पदं संन्यासस्य चतो तत्त्वं वक्तुमर्हस्य शाश्वतं। किं त्याज्यं किं च कर्तव्यं किं धर्मः परमः स्मृतः। येन मानव जातिः स्यात् प्रकाश मार्गे गामिनीं। पृथ्वी माता उवाच शृणु पुत्रे प्रवक्ष्यामि मोक्षमार्गं सनातनं। न केवलं वनं गत्वा मोक्षः सिद्ध्यति कस्यचित्। न गृहत्यागमात्रेण न च वस्त्रपरिवर्तनेः। चित्तशुद्धया भवेत् मोक्षो धर्म प्रेम समन्वितः। काम क्रोधो तथा लोभं द्वेषमोहो विशेषतः। एतान् त्यक्त्वा मनुष्यः स्यात् मुक्तिमार्गे व्यवस्थितः। अहंकारं परित्यज्य ममता च विशेषतः। लोके सेवारतो नित्यं मोक्षमार्गं प्रपद्यते। न कर्म त्याज्यमित्याहो बुद्धिमन्तो मनीषिणः। स्वार्थ त्यागः फलत्यागः संन्यासः प्रकीर्तितः। यः करोति शुभं कर्म लोक कल्याण हेतवे न फलं चिन्तयन् किंचित् स संन्यासी प्रकीर्तितः। अन्नदानं जलरक्षा वृक्षारोपणमेव च मदीये धर्मयज्ञे वे श्रेष्ठ कर्माणि मानवः। नद्यः पावनरूपेण रक्ष्याः श्रद्धा समन्विताः। वनानि जीवनस्यास्युः पालयध्वं प्रयत्नतः। अयं लोको न भोगाय केवलं पुत्र वर्तते। शिक्षार्थं कर्मभूमिश्च देवत्वस्य च साधनम्। यथा छात्रः पुनः पुनः पाठमेवाधिगच्छति तथा जीवः पुनर्जन्म शिक्षां प्राप्नोति कर्मभिः। अधर्मेणार्जितं सर्वं क्षणभङ्गुरमेव हि धर्मेणार्जितमल्पं तु शाश्वतं सुखदं भवेत्। सत्यमूलं महाधर्मः प्रेम तस्य महाफलं। दयारूपा तु शाखास्य शान्तिः पुष्पमनोहरम्। अतः सत्यं समाश्रित्य प्रेम मार्गं समाचर। सर्वभूते हिते युक्तः पृथ्वी पुत्रो भविष्यसि। ज्ञान विभागः एककत्वं विजानाति सर्वभूतेषु मानवः। तज्ज्ञानं सात्विकं विद्धि मातृभाव प्रकाशकम्। येन भेदं प्रपश्यन्ति केवलं नाम रूपतः। तदज्ञानस्य मध्यस्थं राजसं ज्ञान उच्यते। यत् स्वार्थमेव पश्येत तु नान्यात् किंचन सर्वथा। तामसं तज्ज्ञानमुक्तं मोहबन्धे विवर्धनम्। कर्म विभागः यत् कर्म लोकहितायैव प्रेम्णा सम्पद्यते सदा। सात्विकं तद्विजानीयात् शुभभावं समन्वितम्। यत् कर्म फललोभेन कीर्त्यर्थं वा प्रजायते। राजसं तद्विजानीयात् बन्धनस्यैव कारणम्। यत् कर्मं हिंसया युक्त मोहद्वेष समन्वितम्। तामसं तद्विजानीयात् दुःखबीज प्रवर्धनम्। कर्तृविभागः अहंकार विहीनश्च धैर्ययुक्तो दयान्वितः। सात्विकः कर्ता विज्ञेय कर्मयोगे विशारदः। फललोभी च दम्भी च स्पर्धायुक्तो निरन्तरम्। राजसः कर्ता विज्ञेयः कर्मबन्धे समन्वितम्। आलसी क्रूरचित्तश्च प्रमादी च निरन्तरम्। तामसः कर्ता विज्ञेयः स्वविनाशके प्रवर्तकः। सुख विभागः यत् सुखं शान्तिरं नित्यं सत्यधर्म समुद्भवम्। प्रारंभे कठिनं भाति परिणामे अमृतोपमम्। यत् सुखं विषयासक्त्या जायते क्षणिकं नृणाम
परिणामे विषयसदृशं राजसं तद्दुदाहृतम् मोहालस्य समुत्थं यत् निद्रायां लभते सुखं तामसं तद्विजानीयात् चेतनाहानिकारकम् पृथिवी मातुः विश्वोपदेशः न जातिर्न कुलं पुत्र न भाषा न च देशता धर्मस्य मापनं लोके गुणकर्मेण केवलम् एकेव धरणी माता एकमेव नभस्तथा एकः सूर्यः प्रकाशाय सर्वेषां जीवनाय च कुतो भेदः कुतो द्वेषः कुतो युद्धं निरर्थकम् यदा सर्वे समात्मानः पृथिवी पुत्राः सनातनः विश्वमेव कुटुम्बं मे सर्वे भ्रातर एव हि एष धर्मः परो नित्यः नान्यो धर्मः सनातनः सत्यं वदते धर्मं च आचरध्वं दयान्विता जीवेषु प्रेम कुर्वन्तो मम वाक्यं निबोधत मां हिंस्याते कञ्चनं प्राणी मा द्विष्यते जलाशयाने मां छिन्द्वप् वनराजीश्च जीवनस्य निधिनिमान् यः पृथिवीं मातरं वेत्ति न भोग्यां वस्तुमातृवत् स एव मम विज्ञानं सम्यक् ज्ञातुं प्रचक्षते भविष्यस्य प्रकाशाय सज्जीभूता भवन्तु वे मानवाः प्रेम संपन्नाः सत्यधर्मपरायणाः दैवी सम्पद्यमाश्रित्य श्रद्धया कर्मयोगतः उन्नतिं प्राप्स्यते सर्वे चेतसा निर्मलेन च अतो जाग्रते जाग्रते पृथिवी पुत्रे काः सदा कालचक्रं प्रवर्तेत न कश्चित् तिष्ठति ध्रुवम् यः स्वहृदि मम वाक्यानि प्रेमणा धार्यते नरः सलोके दीपवत् भूत्वा मार्गदर्शी भविष्यति एष ते कथितः पुत्र मोक्षमार्गः सनातनः शेषं रहस्यं वक्ष्यामि परं शृणु समाहितः पृथिवी माता उवाच नास्ति लोके मया सृष्टं यद्गुणैर्नाभिभूयते सत्त्वरजस्तमोभिश्च सर्वं जीवनमावृतम् स्वभावानुसारतः पुत्र कर्माणि विहितानि वे लोकस्यानुग्रहार्थाय न केवलं स्वजीवने ज्ञानं दया च शौचं च क्षमा सत्यं दमस्तथा एते गुणा महात्मानं लोकदीपाः प्रकीर्तिताः शौर्यं धैर्यं पवित्राणां दुर्बलानां हिते रति एष धर्मः महावीर्य रक्षकाणां सनातनः कृषिर्वाणिज्यमुद्योगः लोकपोषणकारकम् अन्नसमृद्धये नित्यं कर्मयोगः प्रशस्यते स्वकर्मणा समाराध्य जगद्धात्रीं वसुन्धरां मानवः सिद्धिमाप्नोति नान्यमार्गेण कर्हिचित् यतो भूतानि जायन्ते येन जीवन्ति सर्वदा तमेव सेवमानो हि सिद्धिमाप्नोति मानवः स्वधर्मे निधनं श्रेयः परधर्मो भयावह स्वभावयुक्त कर्माणि शुद्धचित्तेन कारयेत् दोषयुक्तमपि कर्म स्वभावं न परित्यजेत् धूमेनाव्रियते बह्निः तथैव कर्म सर्वदा मानव धर्म सारः असक्त बुद्धिः सर्वत्र जितात्मा विगत स्पृहः लोक सेवारतः नित्यं शांति मार्गं प्रपद्यते शृणु मे परमं गुह्यं यत्सारं सर्वशिक्षणां यज्ञात्वा मानवो नित्यं मोक्ष मार्गं प्रपद्यते शुद्ध बुद्धिः शुद्ध हृदयो धृतिमान संयतेन्द्रियः प्रेमणा युक्तो समो भूत्वा सर्वभूतेषु वर्धते एकान्ते चिन्तयेद्येतत् कोऽहं कस्यार्थमागतः
किं कर्तव्यं मया लोके इति नित्यं विचारयेत्। अहंकारं बलं दर्पं कामक्रोधं परिग्रहं विमुच्य निर्ममः शान्तः सुखं ब्रह्ममयं लभेत। प्रसन्नात्मा सदा भूत्वा न शोचति न कांक्षति सर्वभूतेषु समदृष्टि पृथ्वी भक्तिं लभेत् परां। पृथ्वी मातु अन्तिम उपदेशः। भक्त्या मामभिजानाति मातृभावेन मानवः न केवलं स्तुतिगीतेः कर्मणा प्रेमयोक्तया स्वकर्माणि कुर्वाणो लोकमङ्गलहेतवे मदीय कृपया नित्यं शाश्वते शान्तिमश्नुते। चेतसा सर्वकर्माणि धर्माय समर्पयन् मद्भावमधिगच्छेत पुत्रो नात्रास्ति संशयः। यदि प्रेम्णा मदीयं त्वं वचनं धारयिष्यसि सर्वदुःखानि तरिष्यसि मदीय प्रसादतः। यदि दम्भावसान्मोहात् न श्रोष्यसि हितं मम स्वकर्मे बन्धने बद्धो दुःखचक्रे पतस्यसि। स्वभावेन निबद्धस्त्वं कर्म कर्तुं प्रवर्तसे यत् कर्तव्यं तदेव त्वं करिष्यसि न संशयः। हृदये सर्वभूतानां मातृशक्तिः प्रतिष्ठिता सा एव प्रेरयन्त्यन्त जीवनस्य प्रवर्तनम्। तामेव शरणं गच्छ प्रेम भावेन सर्वदा तत्प्रसादात् परां शान्ति स्थानं चाधिगमिष्यसि। परम गुह्योपदेशः इति ते ज्ञानमाख्यातं गुह्यात् गुह्यतरं मया विमृश्य तदशेषेण यथेच्छसि तथा कुरु। भूय शृणु महाबाहो वचनं परमं मम प्रियोऽसि मे पुत्र त्वं हितकाम्या वदामि ते। मन्मना भव मद्भक्तो मद्दर्शी मदनुग्रहः सर्वभूतेषु मां पश्य मम धाम गमिष्यसि। सर्वधर्मान् परित्यज्य मातृधर्ममेकमाश्रयः अहं त्वां सर्वदुःखेभ्यो मोक्षयिष्यामि मां शुचः। पृथ्वी मातुः विश्वसन्देशः। इदं रहस्य पवित्रं च श्रद्धावद्भ्यः प्रदीयताम् लोकहिताय नित्यं च प्रेम्णां सम्प्रचार्यताम्। य इमां पृथिवीं गीतां वेषु प्रचारयेत् समे प्रियतमो लोके धर्मदीपो भविष्यति। न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः यः प्रेमे धर्ममेतश्च जगति स्थापयिष्यति। यः श्रद्धया पठेदेतां शृणुयाद्धा समाहितः तस्य चित्ते प्रसन्नत्वं शान्तिर्भवति शाश्वती। श्रद्धावान् सूयश्च शृणुयाद्यति मानवः स पुण्यलोकान् वाप्नोति धर्ममार्गे प्रतिष्ठितः। मानव उवाच नष्टमोहः स्मृतिर्लब्धा त्वत्प्रसादात् तव मातरि स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। दिव्यमानव उवाच इत्यहं श्रुतवान् दिव्यां पृथिवी मातुः कथां शुभां धर्मप्रेमे मयि पुण्यां लोकमङ्गलकारिणीं। विस्मयो मे महान् जातः श्रुत्वेदं योगमुत्तमं यत्र मातां स्वयं भूमिः पुत्रान् धर्मे नियोजयेत्। स्मरामि पुनः पुनश्चैतत् संवादं पावनं शुभं स्मृत्वा स्मृत्वा हृष्याम्येव पृथिवी मातुः कृपा महत्। यत्र सत्यं यत्र धर्मो यत्र प्रेम सनातनं यत्र दया च शान्तिश्च तत्र श्री विजयो ध्रुवः। यत्र पृथिवी माता पूज्यां न केवलं वचोभिरपि कर्मणा रक्षते नित्यं तत्र कल्याणमक्षयम्। एवं समाप्तः पृथिवी गीता मातृधर्म प्रकाशिनीं
मानवानां हितार्थाय शान्ते च जगत्त्रये। इति श्रीपृथ्वीगीतासु मोक्षसंन्यासयोगो नाम 18 अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम जगदम्बिकायै नमः। ओम जगदम्बिकायै नमः। ओम जगदम्बिकायै नमः। ओम शांति शांति शांति।